ॐ श्रीगुरुभ्यो नमः। हरिविवों संसमिध्युवसे विषण्णग्ने विश्वाग्नायः एवस्वते समिध्यसे स नो वसूर्या भव सङ्घच्छत्वं संवदत्वं संवो मणांसि जानतां देवाभागं यथा पूर्वहे संध्यानाना उपासते समानो मन्त्रः समितिः समानी समानं मनः सह चित्रयेषां समानमन्त्रमभिमन्त्रयेवाह समानेन ॐ हविषः जुहोमि समानीव आहुरुतिः समाना हृदयानि वः समानमस्तु ॐ मनो यथा वः सुसहासति। ॐ शान्ति शान्ति शान्तिः। ॐ श्रीगुरुभ्यो नमः। हरिविवोम्।